चिन्मण्डले बिम्भेवा गणपतिम् आवाहयामि वहं च मे कृष्णपच्चञ्च मे ग्राम्याश्च मे बसवारण्याश्च येन कल्पताम् चित्तं च मे विद्युश्च मे भूतं च मे बोधिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च एवश्च मायतिश्च मे गतिश्च मे रुद्राध्यायेन मकेशमठेन पञ्चमो नमाकाः ॐ नमो भगवते रुद्राय रः ॐ नमो ज्येष्ठाय च कनिष्ठाय च पूर्वजाय च परजाय च नमो मध्यमाय च विकल्पाय च नमो जगन्याय च बुद्ध्याय च नमः सोम्याय नमो हन्त्रे च हमेशे च नमो वृक्षेभ्यो हरिकेशभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्ते च